ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्वहतीयप्रकरणे अथवा ठगधिकारप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। तस्मिन् नवमे पाठे अस्माभिः सर्वादौ तत्र सूत्रं पठितम् अवक्रयः इति। तत्र षष्ठ्यन्तात् प्रातिपदिकात् अवक्रयार्थे तत्र औत्सर्गिकः ठक् इति प्रत्ययः भवति। तस्य अवक्रयः इत्यस्मिन् अर्थे तत्र अस्माभिः आपणस्य अवक्रयः आपणिकः इति रूपं साधितं। राजग्राह्यं द्रव्यम् अवक्रयः भवति इति पठितं। तदनन्तरं तदस्य पण्यम् इति रूपं साधितं। तत् अस्य पण्यम् इत्यस्मिन् अर्थे अपूपशब्दात् अथवा तदेव प्रथमान्तात् शब्दात् ठक् इति प्रत्ययः भवति। अपूपाः पण्यम् अस्य इति आपूपिकः इति रूपम् अस्माभिः साधितं। ततश्च लवणाट्ठञ् इति रूपम् अग्रिमम् अस्माभिः साधितं। तत्र तदस्य पण्यम् इत्यस्मिन् अर्थे लवण इत्यस्मात् प्रथमान्तात् शब्दात् ठञ् प्रत्ययः भवति। लावणिकः इति रूपं तत्र साधितं। तदनन्तरं किसरादिभ्यष्ठन् इति सूत्रम् अस्माभिः पठितं। किसरादिगणे पठितेभ्यः शब्देभ्यः ष्ठन् इति प्रत्ययो भवति इति तस्य अर्थः दृष्टः। समीचीनम्। अतः तत्र तदस्य पण्यम् इत्यस्मिन् अर्थे एव प्रथमान्तेभ्यः किसरादिगणे पठितेभ्यः शब्देभ्यः ष्ठन् प्रत्ययः भवति इति पठितं। तत्र किसरं पण्यम् अस्य इति किसरिकः इति उदाहरणं पठितं। षित्वात् स्त्रियान्तु किसरिकी इति तत्र रूपं भवति। किसरादिगणे पठिताः शब्दाः सुगन्धिद्रव्यविशेषवाचिनः भवन्ति इति मूले एव तत्र उक्तम्। तदनन्तरं शलालुनोऽन्यतरस्याम् इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र शलालु इति उकारान्तात् प्रातिपदिकात् तत्र तदस्य पण्यम् इत्यस्मिन् अर्थे विकल्पेन ष्ठन् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। पक्षे ठगपि भवति। अतः शलालुकः शलालुकी शालालुकः शालालुकी इति उदाहरणानि तत्र दृष्टानि। शलालुशब्दोऽपि सुगन्धिद्रव्यविशेषः भवति इति तत्र अस्माभिः ज्ञातम्। ततः परं शिल्पम् इति रूपम् इति सूत्रं पठितं। तदस्य इत्यस्य अनुवर्तनं तत्र भवति। तदस्य शिल्पम् इत्यस्मिन् अर्थे मृदङ्गवादनं शिल्पम् अस्य इति मार्दङ्गिकः इति रूपं तत्र अस्माभिः पठितं। ततः मड्डुकझरझरादणन्यतरस्याम् इति अग्रिमं सूत्रम् अस्माभिः तत्र पठितं। तत्र मड्डुकवादनं शिल्पम् अस्य इति माड्डुकिकः इति रूपद्वयं पठितं। झर्झरवादनं शीलमस्य इति झार्झरः झार्झरिकः इति रूपम् अस्माभिः पठितं। तदस्य शिल्पम् इत्यस्मिन् अर्थे। तदनन्तरं प्रहरणम् इति सूत्रं पठितं। तदस्य इति तत्र अनुवर्तते। तदस्य प्रहरणम् इत्यस्मिन् अर्थे प्रथमान्तात् ठक् प्रत्ययः भवति तस्य अर्थः दृष्टः। असिः प्रहरणमस्य इति आसिकः धानुष्कः इति रूपद्वयं तत्र अस्माभिः पठितं। ततश्च तत्र परश्वधाठञ्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तदस्य प्रहरणम् इत्यस्मिन् अर्थे परश्वधः शब्दात् ठञ् प्रत्यये सति अपि च तत्र ठञ् प्रत्यये सति पारश्वधिकः इति रूपम् अस्माभिः साधितं। ततः परं शक्तियष्ट्योरीकक् इति अस्माभिः सूत्रं पठितं। तदस्य प्रहरणम् इत्यस्मिन् अर्थे शक्ति अपि च यष्टि इति आभ्यां शब्दाभ्याम् ईकक् इति प्रत्ययः भवति। शाक्तीकः याष्टिकः शक्तिः प्रहरणमस्य इति शाक्तीकः यष्टिः प्रहरणमस्य इति याष्टिकः इति रूपद्वयं तत्र अस्माभिः साधितं। ततः परम् अस्ति नास्ति दिष्टं मतिः इति सूत्रं पठितम्। अस्ति नास्ति इति विभक्तिप्रतिरूपकात् अव्ययात् अपि च दिष्ट इति शब्दात् च
तत्र तदस्य अस्ति इत्यस्मिन् अर्थे तदस्य नास्ति तदस्य दिष्टम् इति च अर्थत्रये तदस्य तत् अस्य अस्ति इति मतिः यस्य तद् तन्नास्ति इति मतिः यस्य तन्नास्ति तद् तद्दिष्टम् इति मतिः यस्य इति क्रमशः त्रिषु अर्थेषु औत्सर्गिकः ठक् प्रत्ययः पठितः तत्र आस्तिकः नास्तिकः दैष्टिकः इति इमानि रूपाणि साधितानि तदनन्तरं शीलम् इति सूत्रं पठितं तत्रापि तदस्य इत्यस्य अनुवर्तनं दृष्टं तत्र अपूपभक्षणं शीलम् अस्य आपूपिकः इति उदाहरणं तत्र अस्माभिः साधितं ततश्च छत्रादिभ्योऽणः इति सूत्रम् अस्माभिः पठितं छत्रादिगणे पठितेभ्यः शब्देभ्यः तत्र तदस्य शीलम् इत्यस्मिन् अर्थे अणप्रत्ययः भवति तत्र छत्रशब्दस्य विशिष्टः अर्थः लक्षणया दोषाणाम् आवरणं छत्रं भवति तत् शीलम् अस्य अथवा यस्य भवति सः छात्रः इत्युच्यते छत्रशब्दावरणप्रत्यये सति आदिवृद्धौ च सति छात्र इति रूपं सिद्ध्यति इत्यर्थः सम्यक् अपि च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत् तत्र गुरोरिधि शीलमित्यर्थे छत्रादित्वात् णप्रत्यये कृते नाम इदं रूपं सिद्ध्यति इत्यर्थः इति एतावान् विषयः तत्र अस्माभिः गतपाठे पठितः अयं प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य नवमः पाठः सम्पन्नः अधुना तावत् प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्यास्य तत्र दशमः पाठः इदानीम् आरब्धो भवति दशमे पाठे अत्र अग्रिमं सूत्रम् अस्माभिः यत् पठनीयं तद्भवति एवं तच्च कार्मस्ताच्छील्ये इत्यस्ति कार्मस्ताच्छील्ये इत्यस्य सूत्रस्य पदच्छेदः आदौ स्फुटीकर्तव्यः सूत्रे कार्मः इति एकं पदं भवति ततश्च ताच्छील्ये इति द्वितीयं पदं भवति प्रकृते तत्र भस्य अपि च अङ्गस्य इत्यनयोः द्वयोः सूत्रयोः अधिकारः वर्तते किञ्च तत् शीलं यस्य सः तच्छीलः व्याख्याता कथयन्नस्ति ताच्छील्ये इति शब्दस्य अर्थं कथयन्नस्ति ताच्छील्ये द्वितीयं पदम् अस्ति खलु सूत्रे सप्तम्यन्तञ्च तत् नाम सप्तमी विभक्तेः एकवचनान्तञ्च तर्हि तत्र तत् शीलं यस्य सः तच्छीलः समीचीनं तस्य भावः अर्थात् तच्छीलस्य भावः ताच्छील्यं भवति षैं प्रत्ययः भवति तस्य भावः इत्यस्मिन् अर्थे गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यनेन ताच्छील्यम् इति रूपं तत्र सिद्धं भवति कथयति तस्मिन् वाच्ये कार्मः इति भवति इत्यर्थः तस्मिन् वाच्ये नाम तादृशे अर्थे कार्मः इति रूपं तत्र निपात्यते इत्यर्थः समीचीनं कथयति अणप्रत्यये परे तिलोपः स्यादिति यावत् तदाह एवं खलु नाम तत्र तच्छीलार्थे अणप्रत्यये परतः अणप्रत्ययान्तः एषः शब्दः खलु अत्र निपात्यते अतः तत्र अणप्रत्यये परतः नस्तद्धिते यतः कर्मन् इति शब्दः वर्तते कर्मन् इत्यस्मात् शब्दात् अणि सति तत्र नाम कार्मः इति रूपं तत्र साध्यते
तर्हि कथयति णप्रत्यये परे टिलोपः स्यादिति यावत् न णप्रत्ययः यदा परतः भवति तदा टिलोपः अत्र निपात्यते। अन् इति भागः यः तत्र वर्तते तस्य लोपः भवति। तत्र कर्म ण आदिवृद्धिस्तु भवत्येव कार्म अकार्म सुप्रत्ययः सस्य ऋत्विसर्गे सति कार्मः इति रूपं सिद्धं भवति। एवं खलु कर्मशीलम् अस्य इत्यस्मिन् अर्थे। सम्यक्। तर्हि कथयति तदाह तत्र कथयति व्याख्याता टिलोपो निपात्यते इति मूले पश्यन्तु। मूले उक्तवान् खलु कार्म इति ताच्छील्येणे णे प्रत्यये परतः टिलोपः निपात्यते, टिलोपस्य निपातनं क्रियते इति। समीचीनम्। अन्यथा अन् इत्यनेन प्रकृतिभावः भवति स्म इत्यर्थः। तथा चेत् कार्मणः इति अनिष्टं रूपं लभ्यते स्म। रूपं तु कार्मः इत्येव अपेक्षितः। कर्मशीलं यस्य सः कार्मः भवति इत्यर्थे इति भावः। सम्यक्। ततः अनन्तरं तत्र अग्रे उच्यते व्याख्यात्र णेपि इत्यनन्तरं मूले पश्यन्तु। णेपि क्वागतम् अग्रे अस्ति तत्तु। ततः पूर्वं मूले अन्याः पङ्क्तयः अपि पठनीयाः। कर्मशीलः कार्मः नाम तत्र सिद्धः शब्दः यः सूत्रे पठितः कार्मः इति नाम यत्पदं निपातितं तस्य अर्थं कथयन्नस्ति। कर्मशीलः कार्मः भवति कथयति नस्तद्धिते इत्येव सिद्धे। एवं खलु अणकार्यं ताच्छीलिकेणेपि इति नाम टिलोपः यः वर्तते अत्र सः नस्तद्धिते इत्यनेन एव सिद्ध्यति खलु वा न वा? आम् आम् नस्तद्धिते इत्यनेन एव एषः टिलोपः साधयितुं शक्यते किल। टिलोपः भविष्यति। किमर्थम् अत्र टिलोप निपातनार्थं कार्मः इति शब्दः पठ्यते वा न वा? तर्हि भवन्तः चिन्तयेयुः टिलोपः कथं भविष्यति। टिलोपस्य अपवादः प्रकृतिभावः अस्ति खलु। कः? अन् अणिपरतः अन् प्रकृत्या स्यात् इति तस्य अर्थः अस्माभिः पठितः। तेन प्रकृतिभावः भविष्यति। परन्तु भोः अण क्व अस्ति परतः? परतः अण अस्ति वा? परतः तु ण अस्ति। वा न वा? परतः तु णप्रत्ययः खलु वर्तते। परतः अण नास्ति, अणभिन्नः अणभिन्नः एवं खलु। तदेव मूले उक्तवान् नस्तद्धिते इत्येव सिद्धे अणकार्यं ताच्छीलिके णेपि नाम अणकार्यं यद् वर्तते तत् ताच्छीलिके णे परतः अपि भवेत् इति ज्ञापयति अत्र निपातनम्। एषा परिभाषा अस्ति। अपि च एषा परिभाषा अस्माभिः स्त्रीप्रत्ययप्रकरणे टिड्ढाणयद्वयसज् इत्यत्र चौरी इति रूपसाधनवेलायां पठिता आसीत्। भवन्तः स्मरेयुः। सम्यक्। एवं खलु। तर्हि अत्र किं ज्ञाप्यते नाम अणकार्यं ताच्छीलिके णेपि भवति इति यदुक्तं अत्र सत्यम्। अत्र परतः णप्रत्ययः नास्ति। परतः अत्र कः प्रत्ययः वर्तते? क्षन्तव्यं, परतः अणप्रत्ययः नास्ति। परतः कः प्रत्ययः वर्तते? परतः अत्र णप्रत्ययः वर्तते। एवं खलु। तर्हि णप्रत्ययः परतः नास्ति चेत् अन् इति यः प्रकृतिभावः अस्ति सः प्राप्तः न भवति खलु वा न वा?
अन् इति यतः तस्य कृते तु अणपरतः अपेक्षितः भवति। अत्र तु परतः कः वर्तते, अत्र तु अणापरतः वर्तते। तर्हि यदा प्रकृतिभावः एव अत्र प्राप्तः न भवति तर्हि तु नस्तद्धिते इत्यनेन एव टिलोपः खलु भविष्यति। का वा अपेक्षया अत्र कार्मस्ताच्छील्य इति सूत्रं पठित्वा कार्मः इत्यत्र टिलोपनिपातनस्य। एवं खलु अतीव ध्यानेन श्रोतव्यम्। एषा परिभाषा कथं ज्ञापिता भवति का अणकार्यं ताच्छीलिकेणेऽपि या च अस्माभिः स्त्रीप्रत्ययप्रकरणे पठिता तत्रापि विस्तरेण एवमेव चर्चितमासीत् भवन्तः स्मरेयुः। एवं खलु तर्हि अत्र समाधानम् उच्यते। अणकार्यं ताच्छीलिकेणे अपि भवति भोः, अर्थात् ताच्छीलिकार्थे विहितः यः अणप्रत्ययः तस्मिन् परतः अणकार्यं भवति इति ज्ञायते सूत्रकारस्य एतेन निपातनेन। एवं खलु यदि अणप्रत्यये परतः अन् इति प्रकृतिभावः न प्राप्नोति वा न वा, तर्हि तु नस्तद्धिते इत्यनेन एव अत्र कर्मन् अण् इत्यवस्थायाम् अन् इति टिभागस्य लोपः खलु भवति स्म। का वा अपेक्षा निपातनस्य, नाम टिलोपनिपातनस्य अपेक्षा का? वा न वा? तर्हि अत्र ज्ञायते यत् अत्र अणप्रत्यये परतः अपि अणकार्यं भवति इति। अणप्रत्ययः अत्र परतः अस्ति, अणकार्यं किम् अस्ति? अणन्निमित्तीकृत्य प्राप्यमाणं कार्यम् अणकार्यं। तत् किं? तद् अन् इत्यनेन प्रकृतिभावः। अन् इत्यनेन यद्यपि उपरिष्टात् दृष्ट्वा ज्ञायते अण इति प्रत्यये परतः प्रकृतिभावः सत्यं, परन्तु अणप्रत्यये परतोऽपि प्रकृतिभावः भवति इति अत्र टिलोपनिपातनेन ज्ञायते। अन्यथा टिलोपनिपातनं व्यर्थं स्यात्, नस्तद्धिते इत्यनेनैव सिद्धे इति अतीव चातुर्येण सूत्रकारेण अत्र ध्वनितं वर्तते। समीचीनम्। अतः अणप्रत्यये परतः अपि अत्र नस्तद्धिते इति टिलोपः, नस्तद्धिते एवम् अन् इति प्रकृतिभावः टिलोपं प्रबाध्य यः प्रवर्तते सः प्रवर्तते इति ज्ञायते। ताच्छीलिके णे अपि, नाम ताच्छीलिके णे प्रत्यये परतः अपि अणकार्यं प्रवर्तते इति ज्ञायते। तदेव कथयन्नस्ति व्याख्याताग्रे, पश्यन्तु। णेपि इत्यनन्तरम् इति ज्ञापनार्थम् इति शेषः, नाम मूले या पङ्क्तिः अस्ति, नाम नस्तद्धिते इत्येव सिद्धे अणकार्यं ताच्छीलिकेणेऽपि इति ज्ञापनार्थम् इति शेषः, नाम इति तत्र योजनीयं, नाम एषा अस्याः परिभाषायाः ज्ञापनार्थम् अत्र कार्मस्ताच्छील्य इति सूत्रे कार्मः इत्यत्र टिलोपनिपातनं कृतम्। कथयति अत्र टिलोपविधिर्हि अन् इति प्रकृतिभावनिवृत्त्यर्थः। तदेव यद्मया अधुना उक्तं तदेव व्याख्यातुः भाषयापि पश्यामः। अत्र टिलोपविधिः कार्मस्थाच्छील्य इत्यत्र अन् इति प्रकृतिभावनिवृत्त्यर्थः, नाम अन् इत्यनेन सूत्रेण यः प्रकृतिभावः प्राप्यमाणः भवति तस्य प्रकृतिभावस्य निवृत्त्यर्थः टिलोपविधिः अत्र वर्तते इति। समीचीनम्। अग्रे उच्यते ततश्च अणिविहितस्य प्रकृतिभावस्य, अणि यः प्रकृतिभावः विहितो भवति तस्य अणप्रत्यये परतः प्रतिषेधात् अणकार्यकारित्वम् अणप्रत्ययस्य ज्ञाप्यते भावः इति। एवं खलु, नाम अणप्रत्यये परतः अपि अणकार्यकारित्वं, नाम अणकार्यस्य कारित्वं, नाम अणकार्यं करोति तत् अणप्रत्यये परतः अपि अणकार्यं भवति इति। अणकार्यं किं? प्रकृतिभावः अन् इत्यनेन यः प्राप्यमाणः वर्तते। तत् अणकार्यकारित्वं कस्य? अणप्रत्ययस्य ज्ञाप्यते, नाम अणन्निमित्तीकृत्य यानि यानि कार्याणि भवन्ति तानि कार्याणि अणप्रत्ययन्निमित्तीकृत्यापि भवन्ति इत्यर्थः।
इति अन्यथा इदं निपातनमेव व्यर्थं स्यात्। तर्हि पश्यन्तु कियता बुद्धिवैभवेन इङ्गितं करोति अस्माकं सूत्रकारः, एतादृशाः परिभाषाः ज्ञापयति। अतीव रहस्यमय्यः परिभाषाः अथवा वचनानि अथवा रहस्यमयाः सिद्धान्ताः ज्ञाप्यन्ते सूत्रकारेण। तेन किं मन्ये अपि च अस्य विचारस्य अवगमनाय भवताम् अधिकः क्लेशः कुतः न, यतः मया पूर्वमपि स्मारितं स्त्रीप्रत्ययप्रकरणे षिड्ढाणे इत्यत्र इदमेव चौरी इति यद्रूपम् अग्रे साधयिष्यते अस्माभिः, तद्रूपमादाय अस्माभिः तत्र विस्तरेण चर्चां कृत्वा अत्र आगतं वर्तते। तत्र इदं सर्वं स्मृतमासीत् अस्माभिः, किं कार्मस्ताच्छील्ये अन्नस्तद्धिते इत्यादि इत्यादि। तेनेति मूले पश्यन्तु, तेन चौरी तापसी इत्यादि सिद्धं कथयति। चुराशीलम् अस्याः तपश्शीलम् अस्याः नाम शब्दद्वयस्यापि तत्र विग्रहं कथयति। इति विग्रहे चुरातपश्शब्दाभ्यां नाम चुरा इति शब्दात् तपस् इति च शब्दात् छत्रादित्वाद् णप्रत्यये सति नाम छत्रादिगणे एतत् शब्दद्वयं पठितमिति कृत्वा णप्रत्ययो भवति। चुराशब्दात् ण, चुराण तपसण सति आदिवृद्धिः भवति। चौरा तापस् यस्य चैतन्येन चौरा इत्यत्र आलोपः, चुरा नाम चोरकार्यं, चौर् चौर तापस् अतापसा इति भवति। एवं खलु कथयति। न प्रत्यये सति तदन्ताभ्यां एवं खलु नाम णप्रत्ययान्ताभ्यां तदन्ताभ्याम् अनन्तकार्ये ङीपि अनन्तकार्य ङीप् कीदृशं कार्यं वर्तते, अनन्तकार्यं वर्तते। केन? टिड्ढाणै द्वयसज टिड्ढ टित् ढ अण ऐ नाम अण्णन्तात् ङीप् भवति। एवं खलु। तर्हि अण्णन्तात् ङीप् उक्तम्, अत्र तु णप्रत्ययः अन्ते वर्तते। अतः णप्रत्ययान्तादपि अत्र ङीपि नाम ङीप् प्रत्ययो भवति। सम्यक्। चौरी तापसी इति सिद्धम् इत्यर्थः। नाम चौरी अपि च तापसी इत्यादीनि रूपाणि सिद्धानि भवन्ति इति अर्थः। सम्यक्। तर्हि ताच्छीलिके णेपि अणकार्यं भवति इत्यत्र इति परिभाषायाः ज्ञापने कार्मस्ताच्छील्ये इत्यत्र पठितं कार्मः इति पदं भवति प्रमाणभूतम् इत्युच्यते। समीचीनम् इत्यस्ति कश्चन विशेषः अत्र। ततश्च अग्रे प्रत्युदाहरणे पृच्छति ताच्छील्ये किं कार्मणः, व्याख्याता तत्र कथयति तस्येदम् इत्यणि कार्मस्ताच्छील्ये इत्यस्य अप्रवृत्त्या अन् इति प्रकृतिभावान् नटिलोपः इति भावः। अत्र तच्छीलार्थः नास्ति। तस्य इदं नाम कर्मणः इदं कार्मणः अथवा कर्मणः अयं कार्मणः इति भवति। तत्र अण इति प्रत्ययः एव, परन्तु ताच्छीलार्थः भावे तत्र कार्मस्ताच्छील्ये इत्यनेन अन् इति तत्र प्रकृतिभावः भवत्येव। प्रकृतिभाववशात् टिलोपः न भवति, अतः अन् इति तथैव तिष्ठति। यदि तु ताच्छीलार्थः भवति तदा तु टिलोपः निपातितः भवत्येव। समीचीनम्। अतः अत्र टिलोपाभावे कर्मणः इदं कार्मणः इति रूपं भवति। ताच्छीलार्थाभावात् प्रकृते टेः अलोपः न भवति, नैव टेः लोपः न भवति, अपि तु टिभागः तथैव तत्र तिष्ठति इत्यर्थः। अलोप एव भवति इत्यर्थः। सम्यक्। इति
प्रत्युदाहरणस्य अस्य अर्थः स्वारस्यञ्च। अस्तु, अस्मिन् सूत्रे चापि एतावान् विशेषः अत्र अस्ति। इदानीं वयम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रं वर्तते एवं: कर्माध्ययने वृत्तम् इति। तत्र कर्माध्ययने इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। वृत्तम् इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। सम्यक्। प्रकृते तदस्य पण्यम् इत्यतः तदस्य इत्यनुवर्तते। नैव, कर्माध्ययने इत्यत्र पदद्वयमस्ति पृथक् पृथक्। कर्म इति एकं पदं वर्तते, कर्मन् इत्यस्य नपुंसकलिङ्गे विद्यमानस्य प्रथमाविभक्तेः एकवचनान्तं भवति कर्मन्। ततः अध्ययने इति सप्तमी विभक्तेः एकवचनान्तं भवति। वृत्तम् इति प्रथमाविभक्तेः एकवचनान्तं च भवति। सम्यक्। अधुना पश्यन्तु। तदस्य पण्यम् इत्यतः तदस्य इत्यनुवर्तते इति कथयति व्याख्याता। सम्यक्। अग्रे अन्यत् किं किम् अनुवर्तते अत्र इति चेत् ठक् औत्सर्गिकः एवं, ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति इमानि च अत्र अनुवर्तन्ते। ततः अत्र सूत्रस्य अर्थः कर्तव्यः। व्याख्याता कथयति तदस्य कर्माध्ययने वृत्तम् इत्यर्थनिर्देशः इति। समीचीनम्। अत्र कर्मशब्देन क्रिया इत्यर्थः गृहीतो भवति। वृत्तम् इत्यस्य अर्थः जातम् अथवा सम्पन्नम् इति सर्वम् अग्रे उत्तरोत्तरम् उदाहरणादिषु अपि स्पष्टं भविष्यति। तदस्य कर्म अध्ययने वृत्तम् इति, नाम तत् अस्य कर्म, नाम तत् कर्म अस्य अध्ययने वृत्तम् अर्थात् प्रवृत्तम् अथवा जातम् अथवा अभूत् अथवा सम्पन्नं तत्कर्म इति अर्थः अस्ति। अर्थः सम्यक् ग्राह्यः, तथैव उदाहरणेषु स्पष्टता भविष्यति इत्यर्थनिर्देशः। अयम् अर्थनिर्देशः वर्तते। कथयति तत्र तदित्यनेन एवं खलु विशेष्येण, तदिति विशेष्यं वर्तते, कर्मवृत्तम् इत्यन्वेति। नाम तद् इति विशेष्येण कर्मवृत्तम् इत्यनयोः तत्र अन्वयः वर्तते। तत्कर्म वृत्तम् अस्य अध्ययने इति तदेव कथयन्नस्ति अग्रे। कर्मशब्दः क्रियापरः। कर्तुरीप्सिततमं कर्म इति न, क्रिया, सामान्यक्रिया, क्रियापरः। वृत्तमिति जातम् अर्थः, तदेव पूर्वम् अपि उक्तं, जातमित्यर्थः अथवा सम्पन्नम् इत्यर्थः। सम्यक्। अग्रे कथयति वृत्तं कर्म प्रति विशेष्य समर्पकं तदिति प्रथमोच्चारितम्। एवं खलु। अतः तद् इति प्रथमान्तम्, अतः प्रथमान्तात् तत्र प्रत्ययः भविष्यति इति भावः। कथयति ततः सूत्रार्थं कथयन्नस्ति अग्रे किं ततश्च अस्य अध्ययनविषये यत्कर्मवृत्तम् इत्यर्थे तच्छब्दगम्यविशेष्यवाचकात् प्रथमान्तात् ठक् स्यादित्यर्थः। नाम यत्कर्म प्रवृत्तम्, एवं खलु, यत्कर्म प्रवृत्तं तत् कर्मशब्दगम्यविशेष्यवाचकात्
ठक् प्रत्ययः भवति इति भावः। उदाहरणेषु स्पष्टता भविष्यति। तदाह प्रथमान्तादिति। मूले पश्यन्तु। प्रथमान्तात् ठक् स्यात् अध्ययने वृत्ता या क्रिया सा चेत् प्रथमान्तस्य अर्थः। अध्ययने या क्रिया वृत्ता नाम जाता सा यदि प्रथमान्तस्य नाम यस्मात् प्रथमान्तात् तत्र प्रत्ययो विधेयः तस्य प्रथमान्तस्य अर्थः यदि भवति तर्हि सम्यक् इति मूले उक्तं। व्याख्यातारं पश्यन्तु। कथयति वृत्तं कर्म प्रति विशेष्य समर्पकादिति शेषः। नाम प्रथमान्तात् नाम किं वृत्तं कर्म नाम यत् कर्म वृत्तम् अर्थात् यत् कर्म जातं तत् प्रति विशेष्य समर्पकात् नाम विशेष्य समर्पकात् शब्दात् इत्यर्थः प्रथमान्तात्। सूत्रार्थे उक्ता खलु अध्ययने वृत्ता या क्रिया अध्ययने वृत्ता अध्ययने अर्थात् अध्ययने इति तत्र सप्तमी श्रूयते खलु सा विषयसप्तमी अस्ति न तु निमित्तसप्तमी। अन्यथा अध्ययनशब्दे परतः इति अर्थः स्यात् तथा न अध्ययने गम्यमाने एवं खलु विषयसप्तमी इति अर्थः बोध्यः। या क्रिया अनेन कर्मशब्दः क्रियापरः इति सूचितं नाम सूत्रार्थे या क्रिया इत्युक्तं खलु तत्र क्रिया कर्मशब्दः अत्र क्रियापरकः वर्तते इति इति ग्रन्थकारेण सूत्रार्थकथनवेलायां सः विषयः सूचितः इति भावः। अग्रे प्रथमान्तस्यार्थ इति तत्र अग्रे उक्तम् अनेन कर्मवृत्तम् इत्येतत् तत्र अनेन कर्मवृत्तम् इत्येतत् तत्र नाम एतदेव अनेन कर्मवृत्तम् इत्येतत् तदित्यस्य प्रथमान्तस्य विशेषणमिति सूचितं केन प्रथमान्तस्यार्थ इति मूले सूत्रार्थः कृतः खलु सा क्रिया या क्रिया नाम अध्ययने वृत्ता या क्रिया सा चेत् प्रथमान्तस्य अर्थः नाम सा क्रिया यदि प्रथमान्तस्य अर्थः भवति तर्हि व्याख्यातरा किमुक्तम् अनेन कर्मवृत्तम् इत्येतत् इति यः अर्थः तदिति प्रथमान्तस्य विशेषणमिति सूचितं नाम यत् प्रथमान्तं यद् वर्तते तस्य विशेषणं भवति नाम प्रथमान्तस्य अर्थभूता सा क्रिया तत् कर्म भवति इत्यर्थः। तद् उदाहरणे स्पष्टी भविष्यति। समीचीनं। ततः कथयति तदित्यनुवृत्तौ कर्मशब्दस्य एव सूत्रे प्रथमानिर्दिष्टत्वात् तथैव प्रत्ययः स्यात् एवं खलु तदस्य पण्यम् इत्यतः तत् इति अनुवर्तते खलु तच्च प्रथमान्तम् अतः तस्य अनुवृत्तौ कर्मशब्दस्य एव सूत्रे प्रथमानिर्दिष्टत्वात् नाम सूत्रे कर्मशब्दस्य एव निर्देशः कृतो भवति तथैव प्रत्ययः स्यात् नाम ततः एव प्रत्ययो भवति न तु तद्विशेष्यवाचकात् परन्तु तस्य विशेष्यवाचकः यः शब्दः तस्मात् प्रत्ययः न भवति प्रथमान्तादेव भवति इति कथयति तस्य प्रथमानिर्दिष्टत्वाभावात् इत्यभिप्रेत्य उदाहरति। प्रथमानिर्दिष्टत्वात् नाम समर्थानां प्रथमाद्वा इति नियमं पुरस्कृत्य इत्यर्थः। सम्यक्। इदानीम् उदाहरणे पश्यन्तु उदाहरणे अपेक्षितं चेत् तर्हि सूत्रार्थस्य पुनः भवन्तः सङ्गतिं कुर्वन्ति यदि तर्हि पूर्णतया सूत्रार्थः अपि स्फुटः भवति। कथयति एकम् अन्यद्वृत्तम् अस्य ऐकान्निक इति तत्र कः अर्थः वस्तुतः उदाहरणस्य नाम तत्र अध्ययने प्रवृत्तः यः छात्रः तस्य परीक्षासमये एकम् अन्यद्वृत्तम् अन्यथा वृत्तम् अन्यथा नाम कश्चन दोषः वस्तु यथा वक्तव्यं तथा न उक्तवान् अन्यदेव उक्तवान् तर्हि तथा एकम् अन्यत् किमपि नाम एकः दोषः कश्चन तस्य प्रवृत्तः अतः
अतः एषः ऐकान्निकः वर्तते। सम्यक्। तर्हि अत्र एकमन्यद्वृत्तम् अस्य इति ऐकान्निकः इति विग्रहः अपि लौकिकविग्रहो मूले दृष्टः, उदाहरणमपि दत्तं। तत्र अग्रे अर्थमपि मूले अर्थमपि कथयन् अस्ति, तदपि वयं पश्चात् द्रक्ष्यामः। सामान्यने तावता उक्तः, मूलेपि द्रक्ष्यामः। तत्र एकम् अन्यद्वृत्तमिति विग्रहे एकसु अन्यत्सु इत्यत्र कथयति व्याख्याता पश्यन्तु। तद्धितोत्तरपदसमाहारे च, तद्धितार्थोत्तरपदसमाहारे च इत्यनेन सूत्रेण समासः क्रियते। अत्र एक अन्यत्, अनयोः द्वयोः शब्दयोः समासो भवति। अन्य, वस्तुतः अन्यशब्दस्य समासः भवति। एकसु अन्यसु, अन्य इत्येव तत्र मूले वक्तव्यम्। अन्यत् इति तु निष्पन्नं रूपं वर्तते। अन्यशब्दस्य नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचने अन्यत् इति रूपं भवति। यथा इतर, इतरत्, कतर, कतरत्, अन्य, अन्यत्। कुतः? अद्दतरादिभ्यः पञ्चभ्यः तेन अदडादेशः भवति। अतः नपुंसकलिङ्गे एवं श्रूयते। समीचीनं। तर्हि तत्र समासः भवति। प्रातिपदिकसंज्ञा सुब्लुक् किमवशिष्यते? एक अन्य इति अवशिष्यते। सम्यक्। एक अन्य सवर्णदीर्घः भवति, एकान्य इति भवति। ततः प्रकृतसूत्रेण केन? कर्माध्ययने वृत्तं। प्रथमान्तात् षष्ठ्यर्थे ठक् स्यात्, अध्ययने वृत्ता या क्रिया सा चेत् प्रथमान्तस्यार्थः। एतेन सूत्रेण ठक् प्रत्ययो भवति। एकान्य ठक्, ठस्य इकादेशः। एकान्य इक, एकान्य इक। तदनन्तरं यकारोत्तरवर्तीयः अकारः, तस्य लोपः भवति। एकान्य इक, एकान्यिक। सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आदिवृद्धिरपि भवति। ऐकान्निकः इति रूपं तत्र सिद्धं भवति। सम्यक्। एवमेव अस्य अर्थमादौ कथयन् अस्ति। तत्र मूले पश्यन्तु किं? प्रवृत्तस्य परीक्षाकाले, ततः पूर्वं यस्याध्ययने प्रवृत्तस्य परीक्षाकाले, नाम अध्ययने प्रवृत्तः यः, तस्य अध्ययने प्रवृत्तस्य परीक्षाकाले विपरीतोच्चारणरूपं स्खलितम् एकं जातं सः। अन्यत्, अन्यत् अर्थात् स्खालित्यं जातं, स्खलितम् एकं यस्य अभूत्। यथा उच्चारणीयमासीत् तथा नोच्चारितवान्, अन्यथा दुष्टं दोषयुक्तम् उच्चारितवान्, सः अत्र विवक्षितः इति भावः। समीचीनम्। एवमेव द्वय्यन्निकः, त्रय्यन्निकः इत्यादीनि रूपाणि अपि भवन्ति। ऐजागमः तत्र विशेषः इति उच्यमानः वर्तते व्याख्यात्र। कथं विग्रहः? तत्र द्वे अन्ये प्रवृत्ते अस्य इति द्वि अन्य ठक् ऐजागमः भवति। द्वय्यन्निकः इति रूपं सिद्धं भवति। मानवः। तदनन्तरं त्रीणि अन्यानि वृत्तानि अस्य इति त्रय्यन्निकः इति अपि रूपं भवितुमर्हति। यद्यपि मूले एतद् रूपद्वयं न दत्तं, परन्तु एवम् अन्यानि अपि रूपाणि भवितुमर्हन्ति इति। एवं पञ्च अथवा चत्वारि अन्यानि प्रवृत्तानि यस्य, सः चतुरन्निकः, आम् चतुरन्निकः, पाञ्चान्निकः अथवा 20 अन्यानि प्रवृत्तानि यस्य, सः वै नैव चातुरन्निक् इति उक्तं खलु, चतुरन्निक् इति न, चातुरन्निक् इति। एवमेव चिन्तयन्तु। 20 अन्यानि प्रवृत्तानि यस्य, सः वैंशत्यान्निकः। एवं रीत्या अनेकं रूपम् अत्र वयं साधयितुं शक्नुमः। रुचिकरं रूपं, विशिष्टः च प्रयोगः एषः अत्र वर्तते। सम्यक्।
उक्तमेव ऐजागमः विशेषः नाम द्वित्रि इति शब्दसन्दर्भे तु ऐजागमः अत्र भवति इत्यर्थः। कुतः यदा नैवाभ्यां पदान्ताभ्यां पूर्वं तुताभ्याम् ऐच् इति तस्य अत्र अवसरः अस्ति, अतः समीचीनम्। एवं खलु। एवञ्च अयं विशेषः अत्र वर्तते। आम्, बहुवचकानां संख्याशब्दानां पूर्वदत्ते सति मया उदाहरणानि कानिचन यानि उक्तानि तानि अपि भवन्ति, परन्तु अन्योपि तत्र कश्चन विशेषः वर्तते। स च विशेषः अग्रिमेण सूत्रेण उच्यमानः वर्तते। अतः अग्रिमं सूत्रम् अधुना वयम् अत्र पश्यामः। तच्च एवं तत्र सूत्रं वर्तते बह्वच पूर्वपदात् ठच् इति। तत्र सूत्रे बह्वच पूर्वपदात् इति प्रथमं पदं वर्तते, पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। ठच् बहुवच पूर्वपदात् ठच्, क्वचित् ठञ् इत्यपि पाठः दृश्यते, पाठभेदः वर्तते। ठच् ठचः ठच् ठच् इति प्रथमाविभक्तेः एकवचनान्तं वर्तते। सम्यक्। बह्वच पूर्वपदात् कथं विग्रहः इति चेत् बहवः अचः यस्मिन् सः बह्वच, तस्मात् बह्वचः, एवं खलु। एवं किल, बह्वचः पूर्वं पूर्वपदं यस्य तत् बह्वच पूर्वपदम्। बहुव्रीहि गर्भबहुव्रीहि समासः अत्र वर्तते, पश्यन्तु। नाम बह्वच इत्यत्रापि बहुव्रीहिः वर्तते, बह्वच पूर्वपदात् इत्यत्रापि बहुव्रीहिः वर्तते इत्यर्थः। अस्तु। अग्रे ठञ् तत्तु ज्ञातमेव। प्रकृते तदस्य पण्यम् इत्यस्मात् सूत्रात् तदस्य इत्यनुवर्तते, एतत् पदद्वयम् अनुवर्तते। अपि च कर्म अध्ययने वृत्तम् इति समग्रमपि सूत्रमत्र अनुवर्तते। अतः व्याख्याता कथयति, पश्यन्तु। तदस्य कर्म अध्ययने वृत्तम् इत्यनुवर्तते, तदाह प्राग्विषये इति। नाम गतसूत्रे यः विषयः पठितः तस्मिन् विषये। गतसूत्रे किं पठितं तदेव। प्रथमान्तात् षष्ठ्यर्थे ठक् स्यात्, अध्ययने वृत्ता या क्रिया सा चेत् प्रथमान्तस्य अर्थः। इदानीं किं वक्तव्यं? प्रथमान्तात् बह्वचः, प्रथमान्तात् बह्वचः षष्ठ्यर्थे ठच् प्रत्ययः भवति। पूर्वं ठक्, अत्र ठच्, एवं खलु। ठच् प्रत्ययः, परन्तु ठञ् इति पाठभेदः यः दृश्यते सः असाधुः। ठच् इत्येव पाठभेदः अस्ति, अन्यथा ठकि ठञ् केवलस्वरभेदः एव स्यात्। अस्तु, पश्यामः। ठच् स्यात् अध्ययने वृत्ता या क्रिया सा चेत् प्रथमान्तस्य अर्थः। सम्यक्। विषयद्वयस्य एव भेदः। ठच् इति प्रत्ययः भिन्नः प्रत्ययः, अपि च प्रथमान्तार्थात् प्रथमान्तम् अत्र यत् पदमपेक्षितं तद् बह्वच अपेक्षितम् इति भेदः। अतः प्राग्विषये इत्यनेन एतावान् सूत्रार्थः तत्र ज्ञेयः। सम्यक्। व्याख्याता कथयति, तदाह प्राग्विषये इति। ततः उदाहरणं प्रस्तूयते, द्वादशान्निक इति। सम्यक्। तदेव कथं तत्र विग्रहः कथं तदेव। द्वादशानि कर्माध्ययने वृत्तानि अस्य, द्वादशानि अन्यानि नाम अन्यथा प्रवृत्तानि तत्र वृत्तानि अस्य, अतः एषः द्वादशान्निकः इति भवति। तत्र मूले उक्तं द्वादश
पाठः द्वादशापपाठाः अस्य जाताः इत्यर्थः। नाम द्वादश अपपाठः, द्वादश दोषयुक्ताः पाठाः अस्य जाताः इति भावः। सम्यक्। तर्हि तत्र द्वादश इत्यस्मात् शब्दात् तत्र अयं ठच् प्रत्ययः नैव, द्वादशान्य इति शब्दात् ठच् प्रत्ययः। ठचः ठ अवशिष्यते, इकादेशः भवति, आदिवृद्धेः प्रसङ्गः नास्ति। द्वादशान्निक सुप्रत्ययः सस्य ऋत्वे सरस्वति, द्वादशान्निक इति रूपं सिद्धं भवति। एवमेव मया विंशतिः शब्दमादाय अपि गतपाठे उक्तं। किं रूपम् उक्तमासीत्? वैंशत्यान्निकः न, वैंशत्यन्निकः इति न, तत्र वृद्धिः न भविष्यति, अतः सः बहुवच् अस्ति। कः शब्दः? विंशतिशब्दः, यः तत्र पूर्वपदभूतः वर्तते। बहुवच् पूर्वपदत्वं यदि भवति तर्हि बहुवच् पूर्वपदत्वम् अस्य विंशतिशब्दस्य वर्तते। सम्यक्। अतः तत्र ठजेव भविष्यति, ठक् न भविष्यति। ठच् चेत् आदिवृद्धिर्न भविष्यति। अतः विंशत्यान्निकः इत्येव रूपं तत्र साधनीयम्, आदिवृद्धिः न कर्तव्या। अतः सः दोषः परिष्करणीयः। सम्यक्। व्याख्याता किं कथयति? एवं त्रयोदशान्निकः, नाम अन्यानि अपि रूपाणि सिद्ध्यन्ति इति कथयति। चित्वां नादिवृद्धिः, नाम ठच् इति प्रत्ययः चित् प्रत्ययः, न तु कित् प्रत्ययः, ञत् प्रत्ययो वा। अतः निमित्ताभावे वृद्धिः न भवति। ञित् णित् कित् वा परतः यदि नास्ति तर्हि कथं वा वृद्धिः? अतः वृद्धिः न भवति इत्यर्थः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे अत्र भवति। ततः अग्रे अत्र सूत्रम् उच्यते। तद्धि एवं हितं भक्षाः इति। हितम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। भक्षाः इत्यपि प्रथमाविभक्त्यन्तं भवति। प्रथमाविभक्ते बहुवचनान्तं तद्भवति। प्रकृते कथयति व्याख्याता, तदस्येत्यनुवृत्तं। कुतः? तदस्य पण्यम् इत्यस्मात्। तत्र षष्ठी चतुर्थ्या विपरिणम्यते। तत्र या षष्ठी विभक्तिः वर्तते, तदस्य अस्य इति, चतुर्थ्या विपरिणम्यते। कुतः? हितयोगात्। हितयोगे च चतुर्थी वाच्या इति अस्माभिः कारकेषु पठितं खलु। ब्राह्मणेभ्यः हितं, गोभ्यः हितम् इत्यादिषु पठितं खलु। अतः अत्रापि तद्वत् चतुर्थी तदर्थार्थपरिहितसुखरक्षितैः, हितसुखरक्षितैः, तेन सूत्रेण, वार्तिकं न सूत्रम्। अस्तु, तादर्थे चतुर्थी वाच्या, तत्तु वार्तिकम् अस्ति। अस्तु, कथयति अग्रे सूत्रार्थं। मूले सूत्रार्थः नोक्तः वा? न, मूले साक्षात् उदाहरणमुक्तम्। अस्तु, तद् अस्मै हितम् इत्यस्मिन् अर्थे प्रथमान्ताट् स्यात्। यद् हितं भक्षाश्चेत् ते स्युः इत्यर्थः। नाम यद् हितं वर्तते, तद् हितं यदि भक्षाः वर्तते, यथा संस्कृतं भक्षाः इत्यत्र पठितं खलु, तदेव व्याख्याता कथयन्नस्ति। संस्कृतं भक्षाः इति वद्व्याख्येयं। नाम यद् खाद्यमानः यदि पदार्थः वर्तते, सः नाम यत् हितं वर्तते अथवा हिताय यद् वर्तते तद्भक्षाः चेत् स्युः। नाम भक्षणपरकाः ते पदार्थाः स्युः, अथवा भक्षणपरकः सः पदार्थः सः स्यात्। यदि तत्र हितमिति एकवचनं, भक्षाः इति बहुवचनम् इति कथम् इति अस्माभिः सर्वं, संस्कृतं भक्षाः इत्यत्र संस्कृतम् इति एकवचनं, भक्षाः इति बहुवचनं कथं तत्र स्फुटीकृतम्। अतः तत्रैव विस्तराय द्रष्टव्यम्। अस्तु, उदाहरणं दत्तं मूले, पश्यन्तु।
अपूपभक्षणं हितम् अस्मै आपूपिकः। नाम अस्मै अपूपभक्षणं हितं वर्तते, नाम अस्य आरोग्याय वर्तते यदि अपूपं खादति। अतः एषः आपूपिकः भवति। अपूप इति शब्दात् औत्सर्गिकः ठक् इकादेशः आदिवृद्धिः अलोपः आपूप इक आपूपिक सुप्रत्ययः सस्यरुत्तविसर्गे सति आपूपिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः तद्व्याख्यानं तद् उदाहरणविषयेपि व्याख्यात्रा किमपि उच्यमानमस्ति। पश्यन्तु, अनेन अपूपशब्दः अपूपभक्षणे लाक्षणिकः इति सूचितम्। अपूपशब्दः अपूपभक्षणार्थे अपि प्रयुज्यते लक्षणया इति उच्यते। अग्रे कथयति अपूपः हितम् इत्यर्थे तु नठक् इति। अभिधानस्वाभाव्यादिति भावः। नाम अपूपः हितम् इत्यर्थे ठक् कर्तुं न शक्यते। अभिधानस्वाभाव्यात् नाम तथा अभिधानं नास्ति। अभिधानस्य स्वाभाव्यम् अर्थात् स्वाभाविकरीत्या अथवा तत्र लोके उदाहरणस्य प्रकृतिः एव अस्मिन् अर्थे दृश्यते। प्रकृतिः नाम तस्य प्रवृत्तिः एव एवं वर्तते। किम् अपूपभक्षणं हितं यस्मै सः आपूपिकः इत्येव उच्यते, न तु अपूपः हितम् इति न उच्यते। अपूपः यावता न भक्ष्येत तावता कथं वा कस्यापि हितं कर्तुं शक्नुयात् आरोग्यदृष्ट्या। अतः अपूपः हितम् इत्यर्थे तु ठक् न भवति, अपूपभक्षणं हितम् अस्मै इत्यस्मिन्नेव अर्थे तत्र ठक् भवति इत्यर्थः। सम्यक्। एतावानेव विशेषः तत्र हितं भक्षाः इति सूत्रगतः अत्र भवति। समीचीनम्। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रिमं सूत्रं भवति एवम्। आम्, तदस्मै दीयते नियतम् इति। सूत्रे पदच्छेदः द्रष्टव्यः। तत् इति प्रथमान्तं प्रथमं पदम्, अस्मै इति द्वितीयं पदं, चतुर्थी विभक्तेः एकवचनम्, इदम् इति मूलशब्दः तत्र भवति। दीयते दाधातोः कर्मणि दीयते इति क्रियापदं भवति। नियतम् इति क्रियाविशेषणं वर्तते। प्रथमान्तं द्वितीयान्तं वा अत्र स्वीकर्तुं शक्यते। क्रियाविशेषणानां द्वितीयान्तता दीक्षितादीनां मते प्रथमान्तता एव इति नागेशादीनां मते अस्ति। अग्रे उच्यते। अत्र किं किम् अनुवर्तते इति चेत् औत्सर्गिकः ठक्, प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमान् वा इति च अत्र अनुवर्तते। सम्यक्। कथयति अस्मिन् अर्थे प्रथमान्तात् ठगित्यर्थः। कस्मिन् अर्थे? तत् अस्मै दीयते इत्यस्मिन् अर्थे। तदिति प्रथमान्तं तत्र इति अस्माभिः पठितमेव। अग्रे कथयति व्याख्याता नियुक्तम् इति पाठान्तरं, नाम नियुक्तम् इत्यपि पाठान्तरं तत्र दृश्यते। सम्यक्। नियतमित्यर्थः। नियुक्तं नाम नियुक्तम् इत्यस्यापि नियतमित्येव अर्थः, नाम उभयोः समानम् अर्थम् इति, असमानः अर्थः इति। तर्हि तत्र उदाहर्यते किम् अग्रभोजनं नियतं दीयते अस्मै आग्रभोजनिकः। एवं खलु? नियतं नाम नियमपूर्वकतया प्रतिदिनं। अग्रभोजनं नाम यद्भोजनम् आदौ निर्मीयते अथवा भोजनम् आदौ दीयते, प्रथमतया यस्मै दीयते तद् अग्रभोजनम् इत्युच्यते। तदग्रभोजनं नियतं दीयते अस्मै, सः अयम्
आग्रभोजनिकः इत्युच्यते। अग्रभोजन इत्यस्मात् शब्दात् तदस्य दीयते तदस्मै दीयते नियतम् इत्यनेन सूत्रेण ठकि सति अग्रभोजन ठक् इकादेशः आदिवृद्धिः आग्रभोजन इका तदनन्तरम् आग्रभोजन इत्यतनकारोत्तरवर्तिनः अकारस्य लोपे सति आग्रभोजनिकः आग्रभोजनिका इति सुप्रत्ययः सस्य ऋत्वविसर्गे सति आग्रभोजनिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। एतावान् विशेषः एव एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं प्रविशामः। तच्च भवति एवम्। श्राणामांसौदनाट्टिठन् इति सूत्रे श्राणामांसौदनात् इति एकं पदं पञ्चमीविभक्तेः एकवचनान्तं भवति। टिठन् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। श्राणा च मांसौदनं च श्राणामांसौदनं तस्मात् श्राणामांसौदनात् समाहारद्वन्द्वसमासः अत्र भवति। सम्यक्। अग्रे उच्यते तदस्मै दीयते नियतम् इत्येव। नाम तद् अनुवर्तते। तदस्मै दीयते नियतमिति अनुवर्तते। सः अर्थः अत्र अनुवर्तते। कथयति श्राणा यवागूः यवागूः श्राणा भवति तस्याः नामान्तरं भवति। तत्र कोशप्रामाण्यमपि ददाति। यवागुरूष्णिका श्राणा विलेपितरला च सा इत्यमरः इत्यमरे अमरकोशे तत्र उक्तं वर्तते। अतः तित्वं ङीवर्थं तदाह श्राणिकी इति रूपं साधितं तत्र मूले पश्यन्तु। श्राणा नियतं दीयते अस्मै श्राणिकः स्त्रियां श्राणिकी। तर्हि श्राणा इति शब्दात् टाबन्तात् कः प्रत्ययः टिठन्। टिठनः ठ इत्येव अवशिष्यते। टकारः इति संज्ञां प्राप्नोति। अन्त्यः नकारोऽपि इति संज्ञां प्राप्नोति। इकारः तत्र उच्चारणार्थः वर्तते। ठ इत्येव अवशिष्यते। अतः श्राण ठ इकादेशः यस्य इत्यनेन आलोपः श्राणि श्राण इक श्राणिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति श्राणिकः इति रूपं सिद्धं भवति। स्त्रीलिङ्गे तु तावत् श्राणिकी इति रूपं तत्र भवति। सम्यक्। अग्रे कथयति सङ्घातविगृहीतार्थमिति। अग्रे कथयति किम् मांसौदनग्रहणं सङ्घातविगृहीतार्थम् इत्युक्तम्। अर्थात् सङ्घातात् मांसौदनशब्दादपि अत्र टिठन् प्रत्ययः भविष्यति। विगृहीतादपि नाम केवलात् मांसशब्दादपि केवलात् ओदनशब्दादपि अत्र टिठन् इति प्रत्ययः भविष्यति। सम्यक्। कथयति अग्रे व्याख्याता ठकैव सिद्धे नाम ठका एव सिद्धे औदनिक इत्यत्र आदिवृद्ध्यभावार्थं प्रत्ययान्तरविधानमिति भावः। नाम ठका एव साधयितुं शक्यते खलु। कुतः टिठन् इति चेत् औदनिक इत्यत्र आदिवृद्धिः न स्यात्। ठक् यदि स्यात् तर्हि तु आदिवृद्धिः स्यात्। औदनिक इति रूपं स्यात्। तन्मा भवतु एतदर्थं टिठन् विहितः इति। अपि च ओदनग्रहणं सङ्घातविगृहीतार्थम् इति भाष्यात् स्वारस्येन ज्ञायते। अपि च टिठन् इति प्रत्यारम्भेनापि ज्ञायते। अन्यथा मांसौदनिक इति प्रयोगः श्राणिकः इति प्रयोगः श्राणिकी इति च प्रयोगः ठका एव खलु सिद्ध्यति स्म। कुतः टिठन्। अथ एतेनापि ज्ञायते मांसौदनग्रहणम् अत्र सङ्घातविगृहीतार्थं वर्तते। अतः सङ्घातात् अर्थात् समूहात् अर्थात् समस्तपदात् यदा टिठन् भवति तदा मांसौदनिकः इति प्रयोगः। तत्र कथं विग्रहः मांसौदनं नियतं दीयते अस्मै अतः एषः मांसौदनिकः। मांसं नियतं दीयते अस्मै एषः मांसिकः टिठनी सति। ओदनः नियतं दीयते अस्मै एषः ओदनिकः इति रूपं भवति इति अभिप्रायः। एतावानेव च विशेषः अस्मिन् सूत्रे वर्तते।
अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्यास्य अस्माकं क्रमे दशम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।